अहिंसा प्रथमं पुष्पं पुष्पमिन्द्रिय निग्रहः। सर्वभूत दया पुष्पम क्षमा पुष्पम विशेषतः। ज्ञान पुष्पं तपः पुष्पं शांति पुष्पं तथैव च। सत्यमष्टविधं पुष्पम विष्णोः प्रीतिकरं भवेत्। स्वतंत्रतायै अथ राष्ट्ररक्षायै अहिंसा मार्गम् अनुसरते महात्मा गांधी वर्याय वार्तावली पक्षतः सुमनांजलिं समर्पयामि। प्रियान् प्रेक्षकान् च प्रणमामि। इयमहं लता। सत्यनिष्ठा भावेन भूमिं प्रति पुत्रधर्मं पालयद्भ्यः अन्येभ्यः अपि देशभक्तिभ्यः अहं मुकुलः अपि नमनांजलिं समर्पयामि। प्रियान् वार्तावली दर्शकान् च नमामि। प्रियाः दर्शकाः, स्वतंत्रतायै यावती शस्त्रधारकाणाम् आवश्यकता आसीत् तावती एव अनिवार्यता आसीत् शान्तस्थिर मानसानामपि। एतैः वीरैः तु निज जीवनं किं वा सर्वस्वम् एव मातृभूम्यै समर्पितम्। आम्, सत्यव्रताः एव सत्पुरुषाः इति उच्यन्ते। तावत् अद्यतनं सुभाषितमपि एतमेव विचारं सबलं करोति। आत्मज्ञानं समारम्भः तितिक्षा धर्मनित्यता यमर्थान् नापकर्षन्ति स वै पंडित उच्यते। जो अपनी योग्यता से भली भांति परिचित हो और उसी के अनुसार कल्याणकारी कार्य करता हो, जिसमें दुख सहने की शक्ति हो और जो विपरीत स्थिति में भी धर्म पथ से विमुख नहीं होता हो, ऐसा व्यक्ति ही सच्चा ज्ञानी कहलाता है। Those who are aware of their qualities and accordingly work for the welfare of others, those who are able to bear pain and do not deviate from the path of righteousness even in times of adversity, such persons are known to be truly wise. दर्शकाः, धर्मग्रन्थेषु वर्णितानां सदाचाराणाम् आश्रयणम् एव खलु धर्मसाधनम्। सत्यं। सरामः तावत् अग्रिमं प्रवाहि वार्ता प्रभागं प्रति, यत्र सम्पूर्णेऽपि संसारे स्वकर्मपरेण धर्मेण सम्बद्धानां साप्ताहिक्यः परं संक्षिप्ताः मुख्याः वार्ताः प्रस्तूयन्ते। प्रधानमंत्री नरेंद्र मोदी स्वच्छ भारत अभियानस्य द्वितीयं चरणं समारब्धवान्। नवदिल्ल्यां डॉक्टर अम्बेडकर इंटरनेशनल सेंटर इत्यस्मिन् भवने स्वच्छताभियानसम्बद्धः कार्यक्रमः समायोजितः अभवत्। कार्यक्रमे नगरीयक्षेत्रेषु जलप्रबन्धनं परिष्कर्तुम् अमृत द्वितीयम् इत्याख्या योजना अपि प्रारब्धा। प्रधानमन्त्री उक्तवान् यत् बाबा साहेब इत्यस्य स्वप्नसम्पूर्ण दिशि उभे अभियाने महत्वपूर्णे स्तः। दुबई क्षेत्रे 20-20 शताब्दीकं विशिष्टं प्रदर्शनं समारब्धम्। अत्र भारतं समेत्य जगतः प्रायः 92-100 राष्ट्राणि भागं भजन्ते। भारतं तावदत्र बृहत्तम सहयोगी राष्ट्ररूपेण योजितम् अस्ति। 20-20 शताब्दीकं विशिष्टं प्रदर्शनम् एतत् भारतं $5 ट्रिलियन मितायाः अर्थव्यवस्थायाः विधायक राष्ट्ररूपेण प्रस्तौति। आगामि पर्वाणि समालक्ष्य कोरोना महामारीं यथाशक्यम् उन्मूलयितुं राज्येभ्यः दिग्निर्देशाः प्रसारिताः। केन्द्रीय गृहसचिवः अजय भल्लाः पत्रमाध्यमेन निर्दिष्टवान् यत् स्वास्थ्यमन्त्रालयपक्षतः प्रख्यापितानां निर्देशानां भवेत् अनुपालनम्। एयर मार्शल इत्युपाधिभूषितः विवेकरामचौधरीः भारतीय वायुसैन्यबलस्य अध्यक्षपदम् अलङ्कृतवान्। एतत् अवधेयास्पदं यत् विवेकरामचौधरी स्वीये 39 वर्षीय सेवाकाले 38 शतहोराः यावत् योद्धृविमानानां प्रशिक्षुविमानानां च परिचालनस्य अनुभवी। लेहस्य सिन्धु संस्कृति केन्द्रे प्रथमस्य हिमालय क्षेत्रीय चलचित्र महोत्सवस्य समापनं जातम्। अस्मिन् अवधौ विभिन्न श्रेणी समन्वितानि चलचित्राणि पुरस्कृतानि। लेहे लद्दाखस्य उपराज्यपालः राधाकृष्ण माथुरः, सूचना प्रसारण मन्त्रालयस्य सचिवः अपूर्वचन्द्रः इत्येतौ समेत्य चलचित्र जगतः अनेके प्रथितजनाः उपस्थिताः आसन्। जापानस्य पूर्व विदेशमन्त्री फुमियो किशिदा तत्रत्यः नूतन प्रधानमन्त्री भविष्यति। सत्तारूढं लिबरल डेमोक्रेटिक पार्टी इति दलं किशिदा इत्येनं दलस्य नेतारं चितवत्। किशिदाः तारो कोनो इत्येनं पराजितवान्। सः प्रधानमन्त्री योशिहिदे सुगा इत्यस्य स्थानं स्वीकरिष्यति।
फ्रांस देशस्य पूर्वराष्ट्रपतिः निकोलस् सर्कोजी 2012 वर्षे सम्पादिते उपनिर्वाचने शासनेतरवित्तपोषणप्रकरणे दोषी सिद्धः। न्यायालयेन तस्मै एकवर्षावधये कारागारदण्डः संश्रावितः। केन्द्रशासिते जम्मूकश्मीरे यात्रारतः केन्द्रीय खेलमन्त्री अनुराग सिंह ठाकुरः बडगाम जनपदे अन्तर्जालीयानावरणद्वारा अन्तःपरिसरीय क्रीडाङ्गणत्रयस्य उद्घाटनं कृतवान्। सः प्रोक्तवान् यत् केन्द्रप्रशासनेन जम्मूकश्मीरे आधुनिकरूपेण खेलसंरचनां सुदृढीकर्तुं विकसितुं च 200 कोटि रूप्यकाणि निर्धारितानि सन्ति। लते अक्टोबर् मासस्य 2 दिनाङ्कः कथमिव प्रसिद्धः इति स्मरति भवति? नूनं स्मरामि मुकुल। प्रत्येकमपि भारतीयः एतं दिनाङ्कं स्मरति एव, यतः अयं दिनाङ्कः महात्मा गान्धीवर्यस्य जन्मजयन्तीरूपेण प्रसिद्धः अस्ति। दर्शकाः महात्मा गान्धीवर्यस्य सुकृत्यं संस्मर्य स्वच्छता अभियानादिविषये तस्य प्रेरणापरत्वं प्रस्तुमः अधुना एतेन वृत्तविशेषेण। स्वच्छतायां भवति नूनम् ईश्वरनिवासः। अथ कस्यचिदपि राष्ट्रस्य निर्माणे स्वच्छतायाः स्थानं तु उच्यते सर्वतः उच्चम् एव। महात्मा गान्धीवर्यस्य अपि मतम् आसीत् इदं यत् स्वच्छीकरणं हि ईश्वरभक्तिसाधकम् इव। अत एव तेन स्वच्छता स्थापनापरं शिक्षणं प्रवर्धयितुं बलं प्रदत्तम्। तदीयं कथनमासीत् इदमपि यत् प्रत्येकमपि भारतीयः नागरिकः सम्मिल्य देशे सर्वम् अपि स्वच्छीकर्तुं प्रयतेत इति। महात्मा गान्धीवर्यः तु आत्मनः राष्ट्रस्य च विकासाय स्वच्छताम् एव सर्वतः महत्त्वपूर्णाङ्गरूपेण मनुते स्म। तस्य कथनमासीत् यत् पवित्रात्मने स्वच्छ शरीरे स्थितिः तावती एव महत्त्वपूर्णा यावती ग्राम नगर राज्य देशादिभ्यः स्वच्छतायां निवासः। यतः एतेन एव तत्र तत्र स्थितः जनः अपि स्वच्छः नैष्ठिकः च स्यात्। वस्तुतः स्वच्छता सम्बद्धं महात्मा गान्धी दर्शनम् अत्यन्तं व्यापकम्। एतच्च व्यापकत्वं तेन इदम् अभिधाय व्यक्तीकृतं यत् यदि कश्चन जनः स्वच्छः न तदा सः स्वस्थः स्थातुम् अपि न शक्तः। अथ यदि सः अस्वस्थः एव तदा तु नूनम् असौ न स्वस्थमनस्कः भवितुं शक्नुयात्। वस्तुतः स्वस्थेन मनसा एव स्वस्थचरित्रस्य विकासः सम्भाव्यः। महात्मा गान्धी समारब्धं स्वच्छ भारत स्वप्नं पूरयितुं प्रधानमन्त्रिणा नरेन्द्र मोदिना 2014 अक्टोबर मासिकात् 2 दिनाङ्कात् स्वच्छ भारताभियानं प्रचालितम्। अभियानं च एतत् सफलस्वरूपम् आसादयितुं देशस्य एकैकः अपि नागरिकः तेन इतः संयोजितः। आहत्य एतस्य परिणामः तु अवश्यमेव उत्साहवर्धकः सिद्धः। एतदभियानान्तर्गतम् एव सर्वेभ्यः शौचालयः इत्येतदपि लक्ष्यं प्राप्तम् अभवत्। प्रधानमन्त्रिद्वारा अधुना स्वच्छोद्घोषपूर्वकं द्वितीयं स्वच्छताभियानम् इतः अपि अधिकस्वच्छताभिवर्धनाय आरभ्यते। अवश्यं हि सकले अपि देशे स्वच्छता जनान्दोलनरूपेण परिणता। अथ परितः स्वास्थ्यवर्धक वातावरण निर्माणं हि जाता नूनं जनता प्रकृतिः अधुना। गिरीशमिश्र विहितं नारायण दत्तानूदितं वार्तावलिवृत्तं DD न्यूज़। दर्शकाः, भारतीय ज्ञानधारा किं वा गौरववर्धिनी संस्कृतिः यथा भारतीयानां सम्पोषिका अस्ति तथा एव एषा कथञ्चित् अनेकेषां वैदेशिकानाम् अपि। सर्वथा सत्यं वैदिकविज्ञाने निहितानां रहस्यानां गहनशोधनाय पुराकालतः एव भारतभूमिः वैदेशिकानां कृते आकर्षणकेन्द्रत्वेन अस्ति। तेषु एव गहनशोधकेषु अन्यतमः सुप्रसिद्धः भारतवेत्ता विद्वान् प्रोफेसर मिशेल दनिनो इत्यभिधेयः अस्ति, यः साम्प्रतं गान्धीनगरस्थे भारतीय प्रौद्योगिकी संस्थाने कार्यरतः। तस्य एव दनिनो वर्यस्य संस्कृतसंस्कृतितत्त्वाश्रितान् विचारान् ज्ञातुं साधितम् एतं विशेषसंवादं पश्यामः।
नमस्कारः। अद्य अस्ति वार्तावल्याम् एतादृशः विशिष्टातिथिः। यः हि फ्रांस देशे लब्धजन्मा, परञ्च भारतवर्षं प्रति विशेषरूपेण आकृष्टः। अतः एतेन विपुलभारतस्य भव्यतमस्य च ऐतिह्यस्य विषये अभिज्ञातुं स्वकीयं सम्पूर्णं जीवनं कृतम् अस्ति समर्पितम्। स्वागतं प्रोफेसर मिशेल दनिनो वर्य। नमस्कारः। प्रोफेसर मिशेल वर्य, भारतवर्षं प्रति कथं भवान् आकृष्टः अभवत् इति अस्मिन् सन्दर्भे अस्मान् बोधयतु सर्वप्रथमम्। As a teenager living in France, without any particular difficulty, my family was very harmonious and happy. I was doing well in my studies and so on. But I was feeling a deep dissatisfaction and almost an anxiety at the lack of direction that the Western development, intellectual developments, religious developments, cultural developments have been unable to give to human life. And I had those big questions which many people, of course, ask themselves: what is the use of all of this? Where does it go? Why are we, having those brilliant cities with people working from dawn to dusk and again the next day and again the next day, and basically not knowing what is the purpose of it all? This started a quest, and I kept reading as a teenager here and there, and I came upon collections of, let us say, sayings of Indian masters that including, for example, it included Sri Ramakrishna, Swami Vivekananda, Ramana Maharshi, and several more. And I felt immediately that there's something very central, very essential, at least to me and from my perception, and I wanted to go deeper. प्रोफेसर मिशेल वर्य, भवता ऋग्वेदे वर्णितायाः सरस्वती नद्याः विषये प्रबल जिज्ञासावशात् गंभीरम् अनुसन्धानम् अपि कृतम् अस्ति। तत्सम्बद्धं भवता द लॉस्ट रिवर ऑन द ट्रेल ऑफ द सरस्वती इति पुस्तकम् अपि विलिखितम् अस्ति। भवतः अनुसारेण सरस्वती नद्याः अस्तित्व संदर्भे किम् अस्ति प्रबलं प्रमाणम्? So the pramana, the proof, is actually there in the texts. First of all, we have a long continuity in the text, successive texts of descriptions of that river in a very consistent manner, and a manner that depicts the decline of the river, gradual decline, ultimate extinction. So in the Rig Veda, it's a full river, Maho Arna Sarasvati, of mighty waters. And by the time of the Brahmanas, already the river has broken up somewhere, because there is a point called Vinashana, the loss of the river, the disappearance of the river, sometimes also called Adarshana in other texts. So something has happened to it. And the evolution continues. By the time of the Mahabharata, we find that the river gets lost in the sands of the desert. And though it reappears at other places, for example, Balarama conducts a pilgrimage from Prabhas, which may not be the same location exactly as today's Prabhas Patan. And upstream, all the way to the Shivalik hills. So there is a consistency of text. It is not at all a mythical river. We can speak of a mythical Saraswati only at Prayag, where, yes, artificially, as a kind of cultural device to remember the river, Saraswati was pinned on. There you may say it is mythical. But in Western India, from Shivaliks across Haryana, Rajasthan, Indian Punjab, and ultimately all the way to the Rann of Kutch, there is no need of proof, because the text is quite clear. And this is what led in the 19th century. We always think it's a recent discovery, not at all. What led a number of scholars, Sanskritists, geographers, Indologists, and beginning with a French geographer in 1855, Louis Vivien de Saint-Martin, who wrote a book on the geography of Northwest India based on the Rig Vedic hymns.
where he identified this river clearly located by Rig Veda in the Nadistuti Sukta between Yamuna and Satluj. Satluj is Shatudri. And Shatadru rather. Shatadru will become Shatudri later. And clearly he identified, because of some recent topographic surveys by British military officials, this French geographer put together the textual evidence from Rig Veda, the recent topographic surveys, and what he called a recent tradition, or rather a continuous tradition, which still had a small Saraswati river already listed in British maps in the 18th century, clearly marked across a dozen maps in the 19th century. And he said all these three things together show us that this is the relic, this large bed identified in Haryana, Punjab, Rajasthan, called the Ghaggar River, and Hakra in what is today Pakistan, the continuation of the same wide and mostly dry bed, must have been the relic of the Vedic Saraswati River. So this was uttered in 1855, and immediately all Indologists, Sanskritists like Max Muller, archaeologists like Alexander Cunningham, and many others accepted this identification because it was quite obvious in a way, and therefore I consider that we do not need a proof. The river did exist. Why should a continuity of Indian texts across perhaps 2,000 years invent such a river and even its description of a declining and ultimately disappearing river? It would not make any sense. So this is very briefly the story of the river and its identification. And of course, I have gone into much deeper details, and we have now a number of geological studies to also confirm that there was a very powerful river, but its evolution is a little more complex than what had been earlier thought. So that is another development. प्रोफेसर मिशेल वर्यो, अहं भवतः एतद् अपि मन्तव्यं ज्ञातुम् इच्छामि यत् संसाराय भारतीयस्य गणितशास्त्रस्य खगोलशास्त्रस्य च कियत् अवदानं भवान् पश्यति? Indian civilization interacted a lot with China, with Southeast Asia, all the way to Japan. It interacted with Central Asia. It interacted with Mesopotamia, with Greece, with Egypt in a more limited way, and with the Roman Empire later on, and so on. So this is essential if we, and of course with the Arabic civilization still later. So we forget that these interactions work in complex ways. So sometimes, yes, there is a transmission very clearly from India. For example, the decimal number based on the zero, and zero is, as a number, which is the great advance of India, because some other civilizations had a kind of a zero, but they could not make it a workable number. It was India that integrated zero as a full-fledged number in the system. This must have happened about first or second century of the Common Era, or AD if you prefer. So this was a very clear gift from India which has been traced. If we take the overall contribution, even in China in the 8th century, there was an established translation bureau where Indian scholars, and we have one named Gautama, staying there in China and contributing to the translation of Indian texts of mathematics and astronomy into Mandarin, the language at that stage of Chinese development. And therefore, I find objectively that India was much more a giver than a receiver as far as science and technology is concerned. Professor Michel Danino Varyo, भवतां साकं विहितः संवादः निश्चयेन भारत विषये अनुसन्धानरतानाम् अन्येषां वैदेशिकानां च कृते भविष्यति अतीवः प्रेरणाप्रदः। अतः अहं भवते धन्यवादः करोमि पुनः पुनः। नमस्कारः। धन्यवाद नादिया।
भारतीय ज्ञानराशिं प्रति महोदयस्य समर्पणभावः अन्ये च तदीयाः विचाराः अस्माभिः सविस्तरम् अभिज्ञाताः। भारतीय ज्ञानराशेः वैशिष्ट्य वर्णनात् पश्चात् बोधनीयाः दर्शकाः यत् साम्प्रतं किम् अस्ति अग्रे उपस्थापनीयम् इति। दर्शकाः साम्प्रतं तु आगतः समयः गीतानुवादस्पर्धायाः परिणामप्रख्यापनस्य। रङ्गीला रे इत्येतस्य गीतस्य मौलिकानुवादार्थम् एतस्मिन् क्रमे विजेता चितः अस्ति वाराणसेयः आलोककुमारः। एतस्य संशोधनपरस्य गीतानुवादस्य सुमधुरा गायिका अस्ति पुणेस्था यशः श्रीः जोशी। रसिकरे तव रङ्गे रञ्जितं मे मन एवं छद्मकरे शाम्यते न जलेनापि ज्वलोऽयं हो रसिकरे तव रङ्गे रञ्जितं मे मन एवं छद्मकरे शाम्यते न जलेनापि ज्वलोऽयं हो रसिकरे। पक्ष्मसुदोलाभ्यां दामा स्वप्नानां प्रेम्णा बद्धाया त्वमच्छिन्नता। खेला किं रूपा रे किं रूपा सङ्गीन् दीपो नु नृत्यति वर्तिर्म्लायति क्वापि यायाद्रे रुद्यात्वा गायद्रे मनोरे सौख्यं विना। एवं रे प्रेम एवं हि रे रसिकरे तव रङ्गे रञ्जितं मे मन एवं छद्मकरे शाम्यते न जलेनापि ज्वलोऽयं हो रसिकरे। दुःखं वरोहि मे विरहो मे डोली अश्रुमयी शाटी निःश्वासस्य चोली। अग्निं पिबामि रे अम्बुवत् नूनं नारी तु मत्ताहं पीडाया राज्ञी। चेतोदयहते रे छलिताहं लोके किं श्वसनं मे प्रिया। एवं रे प्रेम एवं हि रे रसिकरे तव रङ्गे रञ्जितं मे मन एवं छद्मकरे शाम्यते न जलेनापि ज्वलोऽयं हो रसिकरे। वर्धापनानि सर्वेभ्यः। अधुना तु उद्घोषणीयम् अस्ति अभिनवं स्पर्धागीतम् एतत्। एतस्य गीतस्य यथाशुद्धम् अनुवादम् अस्य मासस्य 11 दिनाङ्कं यावत् अवश्यम् अधिकाधिकसङ्ख्यायां प्रेषयन्तु भवन्तः। ततः अस्य एव मासस्य 16 दिनाङ्के स्पर्धा विजेतृ नामोद्घोषणं करिष्यते। दर्शकाः वार्तावली कार्यक्रमं वीक्ष्य भवन्तः निजविचारान् प्रकटयन्ति। भवतां प्रेषितं प्रतिस्पन्दनं वार्तावली समूहम् इतः अपि विशेषम् आचरितुं नूनं हि अभिप्रेरयति। एवं एव प्रतिक्रियां प्रेषयितुं निवेद्यन्ते भवन्तः। तदर्थम् अस्माकम् अन्तर्जालीय सङ्केतादिकम् अवधारयन्तु। प्रेक्षकाः इदानीम् अस्य अङ्कस्य अवसानकालः समापन्नः।
अग्रिमे अंके नवम घटनाक्रमं संकलय्य पुनरागमिष्यामः। तावत् महात्मा गांधी वर्यस्य एतं संकल्पं पालयामः। जगति यत् परिवर्तनं कामयन्ते भवन्तः तत्तु सर्वे प्रथमं सन्धारयन्तु अन्तः। नमो नमः। रसिका रसिका मार्गानाहं तु ते नूनं हि असिञ्चे मार्गानाहं तु ते नूनं हि असिञ्चे बाहुस्ते किमिव अन्यौ हि बाहु व्यस्मरस्त्वं कथं रम्या रात्रिरे ज्ञाता दृग्भ्यां यदा वार्ता दृग्गता ग्रामावियुक्ता रे स्वप्ना भग्ना सर्वे दृष्टस्त्वं तथापि प्रिया एवं रे प्रेम एवं हि रे रसिकरे तव रङ्गे रञ्जितं मे मनतेवं छद्मकरे शाम्यतेन जलेनापि ज्वलोऽयं हो रसिकरे रसिकरे